विश्वस्वरूपाय विश्वमाङ्गल्यमूर्तये प्रकृतिः पञ्चभूतानि ग्रहालोकासुरास्तथा दिशः कालस्तु सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकराधौतपदां हिमालयः किरीटिनीं ब्रह्मराजस्निरत्नाढ्यां वन्दे भारतमातरम्। महेन्द्रो मलयसह्यो देवतात्मा हिमालयः धियोरेवतको विन्ध्यो गिरिश्चारावलिस्तथा गङ्गा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी अयोध्या मथुरा माया काशी काञ्ची अवन्तिका वैशाली द्वारिका ध्येया पुरी तक्षशिला गया प्रयाग पाटलिपुत्रं विजयानगरं महत् इन्द्रप्रस्थं सोमनाथं तथा अमृतसदाप्रियम्। चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं च गीता सर्वदर्शनानि च जैनागमाष्टपिटक गुरुमन्था सतां गिरः। एष ज्ञाननिधिश्रेष्ठ सर्देयोहृदि सर्वदा। अरुन्धतं सूर्या च सावित्री जानकी सती द्रौपदी कण्डगीर्गार्गी मीरा दुर्गावती तथा लक्ष्मीरहल्या चन्नम्मा रुद्रमाम्बा सुविक्रमा निवेदिता शारदा च रम्या मातृदेवतः। भारत माता की वंदे मातरम। बहुत बहुत धन्यवाद। और मैं अब निवेदन करना चाहूँगा।